भूधातोः कर्तरि विधिलिङ्लकारे परस्मैपदे रूपाणि। भू धातोः कर्तरि विधिलिङ्लकारे परस्मैपदे रूपाणि। भवेत् भवेत् भवेताम् भवेताम् भवेयुः भवेयुः भवेः भवेः भवेतम् भवेतम् भवेत भवेत भवेयम् भवेयम् भवेव भवेव भवेम भवेम भवेत् भवेताम् भवेयुः भवेत् भवेताम् भवेयुः भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेः भवेतम् भवेत भवेः भवेतम् भवेत भवेयम् भवेव भवेम भवेयम् भवेव भवेम भवेयम् भवेव भवेम भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेयम् भवेव भवेम भवेयम् भवेव भवेम भवेयम् भवेव भवेम भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेयम् भवेव भवेम भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेयम् भवेव भवेम भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेयम् भवेव भवेम